ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यवपुतो तशवे नमः। नमस्ते अस्तु धन्वणे बाहुभ्यामुतते नमः। यात ईशः शिवतमा शिवं बभूवते धनुः। शिवाशरव्या यातवतया नो रुद्रमुडया। याते रुद्रशिवा तनूरघोरा पापकाशिनी। तयानस्तनुवासन्तमया गिरिशन्ताभिशाकसीः। यामिषं गिरिशन्तहस्ते विवर्ष्यस्तवे। शिवाङ्गिरित्रतां कुरु माहिगुंसे पुरुषं जगतु। शिवेन वचसा त्वा गिरिशाच्छा वदामसि। यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असतु। अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषकु। अहीगुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः। असौ यस्ताम्रो अरुणवतवभ्रुस्सु मङ्गलः। एचेमागुं रुद्रा अभितो दिक्षुश्रिता सहस्रशो वैशागुं हेडयीमहे। असव्यो वसत्पतिनीलग्रीवो विलोहितः। उतैनं गोपा अदृशन्नदृशन्नुदहार्यः। उतैनं विश्वाभूतानि सदृष्टो मृडयातिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे। अथो ये अससत्त्वानो हन्तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्त्वमुपयोरात्मयोर्ज्यां। याश्च ते हस्तैषवः पराता भगवो वपा। अवतत्यधनुस्त्वगुं सहस्राक्षशते शुधे। निशीर्यशल्यानां मुखा शिवो नः सुमना भव। व्यज्यं धनुःकपर्दिनो विशल्यो बाणभागुम् उत। अनेसन्नस्येषव आभुरस्य निसङ्गतिः। याते हेतिर्मीडुष्टमहस्ते बभूवते धनुः। तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा। नमस्ते अस्त्वायुधाय नातताय धृष्णवे। उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने। परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अथो यशुदिस्तवारे अस्मन्निदेहितं शम्भवे नमः। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो। नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो। नमः सस्पिञ्जराय त्विषीमते पथीनां पतये नमो। नमो बब्लुसाय विव्याधिनेन्नानां पतये नमो। नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो। नमो भवस्य हेत्यै जगतां पतये नमो। नमो रुद्राय तताविने क्षेत्राणां पतये नमो। नमः सूताय हन्त्याय वनानां पतये नमो। नमो रोहितायस्तपतये वृक्षाणां पतये नमो। नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो। नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो। नमो उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो। नमः कृष्णवीताय धावते सत्त्वनां पतये नमः। नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो। नमः ककुभाय निषङ्गिने स्तेनानां पतये नमो। नमो निषङ्गिन इषुधिमते तस्कराणां पतये नमो। नमो वञ्चते परिवञ्चते स्तायूनां पतये नमो। नमो निचेरवे परिचरायारण्यानां पतये नमो। नमः श्रुकाविभ्यो जिगागुं सद्यो मुष्णतां पतये नमो। नमोऽस्ति मध्यो नक्तञ्चरभ्यप्रकुन्तानां पतये नमो। नमो विष्णीशिने गिरिचराय कुलुञ्चानां पतये नमो। नम इषुमध्यो धन्वाविभ्यश्च वो नमो। नम आतन्वाणीभ्यः प्रतिदधानिभ्यश्च वो नमो। नम आयच्चद्यो विषयद्भ्यश्च वो नमो। नमोऽस्यद्यो विद्यद्भ्यश्च वो नमो। नम आसीनेभ्यः शयानेभ्यश्च वो नमो। नमः स्वपद्यो जग्रद्भ्यश्च वो नमो। नमस्तिष्ठद्यो दावद्भ्यश्च वो नमो। नमः सभाभ्यः सभापतिभ्यश्च वो नमो। नमो अश्वेभ्यो स्वपतिभ्यश्च वो नमः। नम आव्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो। नम गुणाभ्यस्तृगुंहरीभ्यश्च वो नमो। नमो वृत्सेभ्यो वृत्सपतिभ्यश्च वो नमो। नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो।
नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्य अक्षुल्लकेभ्यश्च वो नमो नमो रतेभ्यो रतेभ्यश्च वो नमो नमो रतेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्गृहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः क्लालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्ठेभ्यो निषादेभ्यश्च वो नमो नमः इषुकृद्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयुभ्यः स्वनिभ्यश्च वो नमो नमः स्वभ्यः स्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्ठाय च नमो मीडिष्टमाय चेषुमते च नमो रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नम आसवे साजिराय च नमः सेघ्र्याय च सेभ्याय च नम ऊर्म्याय चावस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय चापगल्भाय च नमो जगन्याय च बुद्ध्याय च नमः सोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नम उर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुसेनाय च सुरथाय च नमः सूराय चावभिन्दते च नमो वर्मिने च वरूदिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय चाहनन्याय च नमो दृष्णवे च प्रमृचाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने शेषुधिमते च नमस्तीक्ष्णे शवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सोऽध्याय च सरस्याय च नमो नाध्याय च वैशन्ताय च नमः कोप्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नम ईद्रियाय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः स्यङ्गाय च पशुपतये च नम उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तेढ्याय च कूल्याय च नमः पार्याय च पार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाध्याय च नमः शस्प्याय च फेण्याय च नमः सिकत्याय च प्रवाह्याय च नमः इरिण्याय च प्रपत्याय च नमः किगुंशिलम् नमः इरिण्याय च प्रपत्याय च नमः किगुंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेष्ट्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च शूर्ण्याय च नमः पर्ण्याय च पर्णसिद्ध्याय च नमोपगुरमाणाय च विघ्नते च नमः आखिदते च प्रखिदते च नमो वक्किरिकेभ्यो देवानागुमृदयेभ्यो नमो क्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः द्रापे अन्धसस्पते दरिद्रन्नीललोहित येषां पुरुषाणामेषां पशूनां माभेर्मा रोमो येषां किञ्चनाममतु या ते रुद्धशिवा तनो शिवा विश्वाहवेशजी
शिवा रुद्रस्य भेषजीतयानो मृडजीवसे इमागुं रुद्राय तवसे कबद्धिने क्षयद्वीराय प्रबलामहे मतिं यदा नः समसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं मृडानो रुद्रोतनो मयस्कृति क्षयद्वीराय नमसा विधेमते यच्चञ्चयोश्च मनुराय जे पिता तदस्यामतवरुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकं मानवक्षन्तमुतमानवक्षितं मानो वधे पितरं मोतमातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोके तनये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते आरात्ये घोघ्नवतपूरुषघ्ने क्षयद्वीराय सुं नमस्मेते अस्तु रक्षा च नो अधिश देवभ्रूयधा च नः शर्म यच्छद्विवरः स्तुहि श्रुतं कत्तसदैयुवानं मृगन्न भीममुपहन्तु मुग्रं मृडायदित्रे रुद्धस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः परिणो रुद्रस्य हेतिर्वृणक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरामगवद्यस्तनुष्वमीर्वस्तोकायतनयाय मृडयां मीडुष्टमशिवतमसि वो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्यं वसान आचर पिनाकं बिभ्रदागहीं विकिरतविलोहितनमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराशीनामुखाकृतिं सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषागुं सहस्रयोजने वदन्वानि तन्मसीम् अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधिं नीलग्रीवासिति कण्ठाः सर्वा अधः क्षमाचराः नीलग्रीवासिति कण्ठादिवगुं रुद्रा उपसृताः ये वृक्षेषु सस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विसिकाशक्कबद्धिनः ये अन्नेषु विद्यन्ति पात्रेषु पिबतो जनानो ये पथां पतिरक्षय ऐलवृधा युव्युतः ये तीर्दानि प्रचरन्ति शुकावन्तो निषङ्गिनः ययेतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजने वदन्वानि तन्मसीं नमो रुद्रेभ्यो ये पृथिव्याय्ये अन्तरिक्षे ये दिव्येषामन्नं वातो वर्षमिश्रमस्तेभ्यो दश प्राशेर्दश दक्षिणा दश प्रतीशेर्दशोर्धीशेर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु तेयं दिस्मो यश्च नो द्वेष्टितं वो जम्बे दधामि त्र्यम्बकैजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृता आतु यो रुद्रो अग्नौ यो अप्सुयवोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तमस्तु हि यस्विसुस्तुतन्वायो विश्वस्य क्षयति भेषजस्यां यक्ष्वा महेशौ मनसाय रुद्रन्नमो बिर्देवमसुरन्तु वस्याम् अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषु जोयगुं शिवाभिमर्शनः एते सहस्रवयितुं पाशा मृत्यो मृत्याय हन्तवे तान् यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा प्राणानां ग्रन्थिरसिरुद्रो मा विशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवों ॐ शान्तिः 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 ॐ अग्ना विष्णो सजोषसेमा वर्धन्तु वाङ्गिरः दुम्नैर्वाजे विरागतं वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसृतिश्च मे धीतिश्च मे कृतश्च मे सुरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे सित्तञ्च म आधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च म ओजश्च मे सहश्च म आयुश्च मे जरा च म आत्मा च मे तनोश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थानि च मे पुरोगुंसु च मे शरीराणि च मे ज्येष्ठ्यञ्च म आधिपत्यञ्च मे मन्युश्च मे वामश्च मे मश्च मे अम्बश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राव्या च मे वृद्धञ्च मे वृद्धिश्च मे सत्यञ्च मे सिद्धा च मे जगच्च मे धनञ्च मे वशश्च मे तुषश्च मे क्रीडा च मे मोदश्च मे
जातं च मे जनिष्यमाणं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भोषश्च मे सुगं च मे सुपतं च मरुद्धं च मरुद्यश्च मे क्लुप्तं च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे चञ्च मे मयश्च मे प्रियञ्च मे अनुकामश्च मे कामश्च मे सोमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धत्ता च मे क्षेमश्च मे धृतश्च मे विश्वञ्च मे महच्च मे संविच्च मे ज्ञातञ्च मे सोश्च मे प्रसोश्च मे क्षीरञ्च मे लयश्च मृतञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवातश्च मे दीर्घायुत्वञ्च मे नमित्तञ्च मे भयं च मे सुखं च मे शयनं च मे शोषा च मे सुदिनं च मे ऊर्क्ष मे सोनृता च मे पयश्च मे रसश्च मे घृतं च मे मधुश्च मे सग्दिश्च मे सपीतिश्च मे कृशश्च मे वृष्टिश्च मे जैत्रञ्च मे औदिद्यञ्च मे रयश्च मे रायश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुच मे प्रभुच मे बहुच मे भूयश्च मे पूर्णञ्च मे पूर्णतरञ्च मे कुतश्च मे कूयवाश्च मे अन्नञ्च मे कृच मे बृहयश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे मद्गाश्च मे कल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे अस्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे शीसञ्च मे तपश्च मे श्यामञ्च मे लोहञ्च मे अग्निश्च मे आपश्च मे वीरुदश्च मे ओषधयश्च मे कृष्णपत्यञ्च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञकल्पन्ता वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे वसुष मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्धश्च मे एमश्च मे इतिश्च मे गतिश्च मे अग्निश्च मे इन्दश्च मे सोमश्च मे इन्दश्च मे सविता च मे इन्दश्च मे सरस्वती च मे इन्दश्च मे पूषा च मे इन्दश्च मे बृहस्पतिश्च मे इन्दश्च मे मित्रश्च मे इन्दश्च मे वरुणश्च मे इन्दश्च मे त्वष्ठा च मे इन्दश्च मे धाता च मे इन्दश्च मे विष्णुश्च मे इन्दश्च मे शनौ च मे इन्दश्च मे मरुतश्च मे इन्दश्च मे विश्वे च मे देवा इन्दश्च मे पृथिवी च मे इन्दश्च मे अन्तरिक्षञ्च मे इन्दश्च मे द्यौश्च मे इन्दश्च मे दिशश्च मे इन्दश्च मे मूर्धा च मे इन्दश्च मे प्रजापतिश्च मे इन्दश्च मे अगुंसश्च मे रश्मिश्च मेधाभ्यश्च मेधिपतिश्च मे पागुंसश्च मे अन्तर्यामश्च मे ऐन्द्रवायवश्च मे मैत्रावरुणश्च मे आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्ती च मे आग्रहणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मर्दुग्रहाश्च मे दिग्राह्याश्च मे इन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्वतीयाश्च मे आहेन्द्रश्च मे आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्नीपतश्च मे हार्योजनश्च मे यज्ञश्च मे बर्हिश्च मे वेदिश्च मे दिष्ण्याश्च मे सुषश्च मे सवसाश्च मे ग्रावाणश्च मे स्वरवश्च मुपर्वाश्च मे ऋषवणे च मे द्रोणरसश्च मे वायुव्यानि च मे पूतपृश्च मे आधवनीयश्च मे आग्नेयेन्द्रञ्च मे हविर्दानञ्च मे गृहाश्च मे सदश्च मे पुरोडाशाश्च मे पशताश्च मे ववृतश्च मे स्वकाकारश्च मे अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे शमेदश्च मे पृथिवी च मे दितिश्च मे द्यौश्च मे सक्वरीरङ्गुलयुधिश्च मे यज्ञेन कल्पन्तामर्च मे साम च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मृतञ्च मे होरात्रयोः दृष्ट्यां बृहद्रतन्तरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्सा च मे त्रयविच्च मे त्रयवी च मे दित्यवाच्च मे दित्यौही च मे पञ्चविच्च मे पञ्चवी च मे त्रिवत्सच्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्यौही च मे पष्टवाच्च मे पष्टौही च मे वक्षा च मे वसा च मे ऋषभश्च मे वेहश्च मे नड्वाञ्च मे धेनुश्च मे आयुर्यज्ञकल्पतां प्राणो यज्ञेन कल्पतामपानो यज्ञेन कल्पतां यानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतागश्रोत्रै यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वा यज्ञेन कल्पतामात्मा यज्ञेन कल्पता यज्ञो यज्ञेन कल्पताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे शतसमेष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मेष्ठाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे शतचत्वारिंशच्च मेष्ठाचत्वारिंशच्च मे वाजश्च प्रसवश्च पिजश्च कृतश्च शुभश्च मूर्धा च व्यस्निश्चान्त्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च
इडा देवहुर्मनुर्यज्ञनिर्बृहस्पतिरुक्ता मदानुशगुंसद्विश्वे देवासोक्तवाच पृथिवीमातर्माहि गुंसेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासगुं शुश्रूषेण्या मनुष्येभ्यस्तं मा देवाम् अवन्तु शोभायै पितरो नु वदन्तु। ॐ शान्तिः शान्तिः शान्तिः।